भूतानां यो यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्तदा देवो भगवान् देवकीसुतः अमृतांसोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयन्तस्य सान्ध्यर्थे विनियुज्यते विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यं तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांसोद्भवो भानुर्विधीयम् देवकी नन्दनस्यष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृङ्नन्द्रकी